ఓం శ్రీ శంకరాచార్య విరచిత కనకదారస్తోత్రం వందే వందారు మందారమిందిరానందకందలం అమందానంద సందోహ బంధురం సింధూరాననం అంగం హరేహ పులకభూషణమాశ్రయంతే భృంగాంగనేవ ముకులాభరణాం తమాలాం అంగీకృతా కిల విభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళదేవతాయాः ముగ్ధార్ముహుర్విదతి వదనే మురారేః ప్రేమత్ర ప్రాణిహితాని గతాగతాని మాలాదృశో మధుకరీవ మహోత్పలేయ सा मे श्रियं दिशतु सागरसम्भवायाः विश्वमरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईक्षानेक्षिदतु मयि क्षणामेक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः अमिलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् अकेकरकनीनिकपद्मनेत्रं भुक्ते भवेन्मम भुजाङ्गशयाङ्गनाय कालाम्बुदालिललितोरैसिकैटभारे धाराधरे स्फुरति या तटीदङ्गनेव मातुः समस्तजगतां महनीयमूर्ते भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वान्तरे मुराजितः सितकौस्तुभेया आरावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं पदमतः खलु यत्र भावात् माङ्गल्यभाजि मधुमाधिनि मन्मथेन मय्यापते तदिहमन्तरमेक्षणार्धं मदालसञ्चमकरालय कन्यकायाः दध्यादयानुपवनो द्रवीणाम्बुधारा मस्मिन्न किञ्चन विहङ्ग शिक्षौ वीक्षणे दुष्कर्मकर्ममपनीय चिराय दूरं नारायण प्रणयने नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययाधयाद्रा दृष्ट्या त्रिविष्टपापदं सुलभं भजन्ते दृष्टिपौरुष्टकमलोधरदीप्तिरिष्टां पुष्टिकृशिष्टमम पुष्करविष्टरायाः गीर्धेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेळीषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकाविभावनायै नमोऽस्तु दुर्धोदधिजन्मभूयै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कर्त्यै कमलेक्षणायै नमोऽस्तु भुक्त्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरार्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि
साम्राज्यदाननिरतानि सरोरुहाक्षि त्वान्दान्दवानि दुरिताहरणोद्यतानि मामेव मातारनीशं कमलायन्तु मान्ये यत्कटाक्षसमुपासनविधिः सेवकस्य सकलार्धसम्पदाः सन्तनोति वचनाङ्गमानसै त्वामुरारी हृदयेश्वरी भजे सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यां दीर्घास्तिभिः कनककुम्भमुखाववृष्टा साग्वाहिनी विमलचारुजलापुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकादिनादगृहिणी अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वां करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायः बिल्वाटवी मध्यलसः सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टां पदाम्बोरुहप्राणिपद्मं सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासना प्राणिना ललाटे लिखितमक्षरपन्थे यस्य जन्तोः परिमार्जय मातरङ्गिण ते धनिकद्वारनिवासदुःखदोग्ध्रीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दं स्तुवन्ते स्तुतिभिः रमोभिरन्वाहं त्रायीमयी त्रिभुवनमातरं गुणादिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयः सुवर्णधारस्तोत्रं यशङ्कराचार्यविरचितं त्रिसन्ध्यः पठेत् नित्यं सा कुबेरसमो भवेत्।